अथ श्री व्यासतीर्थविरचितं यन्त्रोद्धारकहनुमत्स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तकुण्डलादिविराजितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थे गिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनूमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः। त्रिवारं यः पठेन्नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम्। इति श्रीव्यासतीर्थविरचितं श्रीयन्त्रोद्धारकहनुमत्स्तोत्रं सम्पूर्णं श्रीमध्वेशार्पणमस्तु।